ॐ श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः। अथातः कियन्तः शिरसीयम् अध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। कियन्तः शिरसि प्रोक्ता रोगारदि च देहिनां कति चाप्यनिलादीनां रोगा मानविकल्पजाः क्षयाः कति समाख्याता पीडका कति चानग गतिः कतिविधा चोक्ता दोषाणां दोषसूदन हुताशवेशस्य वचस्तच्छ्रुत्वा गुरुरब्रवीत् पृष्टवान् असि यत् सौम्य तन्मे शृणु सविस्तरम् दृष्टा पञ्चशिरो रोगा पञ्चेव हृदयामयाः व्याधीनां यदिका षष्टिर्दोषमान विकल्पजा दशाष्टौ च क्षयाः सप्त पीडका माधुमेहिकाः दोषाणां त्रिविधा चोक्ता गतिर्विस्तरतः शृणु सन्धारणात् दिवा स्वप्नात् रात्रौ जागरणान्मदात् उच्चैर्भास्यात् अवश्यायात् प्राग्वातात् अतिमैथुनात् गन्धात् असात्म्यात् आघ्रातात् रजोधूमहिमातपात् गुर्वंलहरितादानात् अतिशीताम्बुसेवनात् शिरोभिघातात् दुष्टामा द्रोदनात् बाष्पनिग्रहात् मेघागमान्मनस्तापात् देशकालविपर्ययात् वातादयः प्रकुप्यन्ति शिरस्यस्रं च दुष्यति ततः शिरसि जायन्ते रोगा विविधलक्षणाः प्राणः प्राणभृतां यत्र श्रिताः सर्वेन्द्रियाणि च यत् उत्तमाङ्गं माङ्गानां शिरस्तदभिधीयते अर्धावभेदको वा स्यात् सर्वं वा रुज्यते शिरः प्रतिश्यामुखनासाक्षी कर्णरोग शिरोभ्रमाः अर्दितं शिरसः कंपो गलमन्या अनुग्रहः विविधाश्चापरे रोगा वातादि कृमिसंभवाः पृथग्दिष्टास्तु ये पञ्च संग्रहे परमर्षिभिः शिरोगदांस्तान् शृणु मे यथा स्वैर्हेतुलक्षणैः उच्चैर्भाष्याति भाष्याभ्यां तीक्ष्णपानात् प्रजागरात् शीतमारुतसंस्पर्शात् व्यवायाद्वेगनिग्रहात् उपवासात् अभिघातात् विरेकात् वमनादति बाष्पशोकभयत्रासात् भारमार्गातिकर्षणात् शिरोगता शिरावृद्धो वायुराविश्य कुप्यते ततः शूलं महत्तस्य वातात् समुपजायते निस्तुज्येते भृशं शङ्कौ घाटा संभिद्यते तथा सभ्रूमध्यं ललाटं च तपति वातिवेदनं वध्येते स्वनतः श्रोत्रे निष्कृष्येते इवाक्षिणी घूर्णतीव शिरः सर्वं सन्दिभ्य इव मुच्यते स्फुरत्यतिशिराजालं स्तभ्यते च शिरोधरा स्निग्धोष्णम् उपशेते च शिरोरोगे नीलात्मके कट्वं लवणक्षार मद्यक्रोधातपानलै पित्तं शिरसि सन्दुष्टं
शिरोरोगाय कल्पते दह्यते रुज्यते तेन शिरः शीतं शुशूयते दह्येते चक्षुषी तृष्णा भ्रमः स्वेदश्च जायते आस्या सुखै स्वप्नसुखैर्गुरुस्निग्धातिभोजने श्लेष्मा शिरसि सन्दुष्टः शिरोरोगाय कल्पते शिरो मन्दरुजं तेन सुप्तं स्तिमितभारिकं भवत्युत्पद्यते तन्द्रा तथा लस्यमरोचकः वाताच्छूलं भ्रमः कम्पः पित्ताद्दाहो मदस्त्रेषा कफाद्गुरुत्वं तन्द्रा च शिरोरोगे त्रिदोषजे तिलक्षीरगुडाजीर्ण पूति सङ्कीर्णभोजनात् क्लेदोश्रेक्कफमांसानां दोषलस्योपजायते ततः शिरसि संक्लेदात् कृमयः पापकर्मणः जनयन्ति शिरोरोगं जाता बीभत्सलक्षणं व्यधच्छेदरुजाकण्डु शोफ दुर्गत्य दुःखितं कृमिरोगातुरं विद्यात् कृमीणां दर्शनेन च शोकोपवासव्यायाम रुक्षशुष्काल्पभोजने वायुराविश्य हृदयं जनयत्युत्तमामृजं वेपथुर्वेष्टनं स्तम्भः प्रमोहः शून्यतादरः हृदिवातातुरे रूपं जीर्णे चात्यर्थवेदना उष्णाम्ललवणक्षार कटुकाजीर्णभोजने मद्यक्रोधातपैश्चाशु हृदि पित्तं प्रकुप्यते हृद्दाहस्तिक्तता वक्रे तिक्ताम्लोद्गीरणं क्लमः तृष्णामूर्छा भ्रमः स्वेदः पित्तरद्रोगलक्षणम् अत्यादानं गुरुस्निग्धम् अचिन्तनमचेष्टनं निद्रासुखं चाप्यधिकं कफहृद्रोगकारणं हृदयं कफहृद्रोगे सुप्तं स्तिमितभारिकं तन्द्रारुचिपरीतस्य भवत्यश्मावृतं यथा हेतुलक्षणसंसर्गात् उच्यते सान्निपातिकः हृद्रोगः कष्टदः कष्ट साध्य उक्तो महर्षिभिः त्रिदोषजेतु हृद्रोगे यो दुरात्मा निषेवते तिलक्षीरगुडादीनि ग्रन्थिस्तस्योपजायते मर्मैकदेशे संक्लेदं रसश्चास्योपगच्छति संक्लेदात् कृमयश्चास्य भवन्त्युपहतात्मनः मर्मैकदेशे ते जाता सर्पन्तो भक्षयन्ति च तुद्यमानं सहृदयं सूचिभिरिव मन्यते छिद्यमानं यथा शस्त्रैर्जातकण्डुं महारुजं हृद्रोगं कृमिजं त्वेतैर्लिङ्गैर्बुद्ध्वा सुदारुणं त्वरेत जेतुं तं विद्वान् विकारं शीघ्रकारिणम् द्विल्बणैकोल्बणैर्षट्शुर्हीनमध्याधिकैश्च षट् समैश्चैको विकारास्ते सन्निपातास्त्रयोदश संसर्गे नवषट्तेभ्यः एकवृद्ध्या समैस्त्रयः पृथक्त्रयश्चतैर्वृद्धैर्व्याधयः पञ्चविंशतिः यथा वृद्धैस्तथा क्षीणैर्दोषेषु पञ्चविंशतिः वृद्धिक्षयकृतश्चान्यो विकल्प उपदेक्ष्यते वृद्धिरेकस्य समता चैकस्यैकस्य संक्षयः द्वन्द्ववृद्धिः क्षयश्चैकस्यैकवृद्धिर्द्वयोः क्षयः
प्रकृतिस्थं यदा पित्तं मारुतः श्लेष्मणः क्षये स्थानात् आदाय गात्रेषु यत्र यत्र विसर्पति तदा भेदश्च दाहश्च तत्र तत्रानवस्थितः गात्रदेशे भवत्यस्य श्रमो दौर्बल्यमेव च प्रकृतिस्थं कफं वायुः क्षीणे पित्ते यदा बली कर्षेत् कुर्यात्तदा शूलं सस्यैत्यस्तम्भगौरवं यदा नीलं प्रकृतिगं पित्तं कफपरीक्षये संवृणद्धि तदा दाहः शूलं चास्योपजायते श्लेष्माणं हि समं पित्तं यदा वातपरीक्षये सन्निरुध्यात् तदा कुर्यात् स तन्द्रा गौरवं ज्वरं प्रवृद्धो हि यदा श्लेष्मा पित्ते क्षीणे समीरणं रुन्द्यात् तदा प्रकुर्वीत शीतकं गौरवं रुजं समीरणे परिक्षीणे कफः पित्तं समत्वगं कुर्वीत सन्निरुद्धानो मृद्वग्नित्वं शिरोग्रहं निद्रां तन्द्रां प्रलापं च हृद्रोगं गात्रगौरवं नखादीनां च पीतत्वं स्थीवनं कफपित्तयोः हीनवातस्य तु श्लेष्मा पित्तेन सहितश्चरन् करोत्यरोचकापाकौ सदनं गौरवं तथा ह्रल्लासमास्य श्रवणं पाण्डुतां दूयनं मदं विरेकस्य च वैषम्यम् अनलस्य च हीनपीतस्य तु श्लेष्मा मारुतेनोपसंहितः स्तम्भं शैत्यं च तोदं च जनायत्यनवस्थितं गौरवं मृदुताम् अग्नेर्भक्ता श्रद्धां प्रवेपनं नखादीनां च शुक्लत्वं गात्रपारुष्यमेव च मारुतस्तु कफे हीने पित्तं च कुपितं द्वयं करोति यानि लिङ्गानि शृणुतानि समासतः भ्रमम् उद्वेष्टनं तोदं दाहं स्फुटनवेपने अङ्गमर्दं परिशोषं दूयनं धूपनं तथा वातपित्तक्षये श्लेष्मा श्रोतांस्य पिदधत्प्रेषं चेष्टाप्रणाशं मूर्छां च वाक्सङ्गं च करोति हि वातश्लेष्मक्षये पित्तं देहौजः श्रंशयच्चरेत् ग्लानिमिन्द्रियदौर्बल्यं तृष्णां मूर्छां क्रियाक्षयं पित्तश्लेष्मक्षये वायुर्मर्माण्यतिनिपीडयन् प्रणाशयति संज्ञां च वेपयत्यथवा नरं दोषा प्रवृद्धा स्वं लिङ्गं दर्शयन्ति यथा बलं क्षीणा जहति लिङ्गं स्वं समः स्वं कर्म कुर्विते वातादीनां रसादीनां मलानाम् ओजसस्तथा क्षयास्तत्रानिलादीनाम् उक्तं संक्षीणलक्षणं घट्टते सहते शब्दं नोच्चैर्द्रवति शूल्यते हृदयं ताम्यति स्वल्प चेष्टस्यापि रसक्षये परुषा स्फुटिताम्लाना त्वग्रुक्षा रक्तसंक्षये मांसक्षये विशेषेण स्फिग्रीवोदरशुष्कता सन्धीनां स्फुटनं ग्लानि रक्षणोरायास एव च लक्षणं मेदसि क्षीणे तनुत्वं चोदरस्य च केशलोमानखश्मश्रु द्विजप्रपतनं श्रमः ज्ञेयमस्ति क्षये लिङ्गं सन्धिशैथिल्यमेव च
शीर्यन्त इव चास्थीनि दुर्बलानि लघूनि च प्रततं वातरोगिणि क्षीणे मज्जनि देहिनां दौर्बल्यं मुखशोषश्च पाण्डुत्वं सदनं श्रमः क्लैब्यं शुक्राविसर्गश्च क्षीणशुक्रस्य लक्षणम् क्षीणे सकृति चान्त्राणि पीडयन्निव मारुतः रुक्षस्योन्नमयन् कुक्षिं तिर्यक् ऊर्ध्वं च गच्छति मूत्रक्षये मूत्रकृच्छं मूत्रवैवर्ण्यमेव च पिपासा बाधते चास्य मुखं च परिशुष्यति मलायनानि चान्यानि शून्यानि च लघूनि च विशुष्काणि च लक्ष्यन्ते यथा स्वं मलसंक्षये बिभेति दुर्बलो भीक्ष्णं ध्यायति व्यथितेन्द्रियः दुश्चायो दुर्मना रुक्षः क्षामश्चैवोजसः क्षये हृदि तिष्ठति यच्छुद्धं रक्तम् ईषत्सपीतकम् ओजः शरीरे सङ्ख्यातं तन्नाशन्ना विनश्यति प्रथमं जायते योजः शरीरेऽस्मिन् शरीरिणां सर्पिर्वर्णं मधुरसं लाजगन्धि प्रजायते भ्रमरै फलपुष्पेभ्यो यथा सम्भ्रियते मधु तद्वद् ओजः स्वकर्मभ्यो गुणैः सम्भ्रियते नृणाम् व्यायामो नशनं चिन्ता रुक्षाल्पप्रमिताशनं वातातपौ भयं शोको रुक्षपानं प्रजागरः कफ शोणितशुक्राणां मलानां चातिवर्तनं कालो भूतोपघातश्च ज्ञातव्या क्षयहेतवः गुरुस्निग्धाम्ललवणा न्यतिमात्रं समस्नतां नवम् अन्नं च पानं च निद्राम् आस्या सुखानि च त्यक्तव्यायामचिन्तानां संशोधनमकुर्वतां श्लेष्मा पित्तं च मेदश्च मांसं चाति प्रवर्धते तैरावृतगतिर्वायु रोज आदाय गच्छति यदा बस्तिं तदा कृच्छ्रो मधुमेहः प्रवर्तते समारुतस्य पित्तस्य कफस्य च मुहुर्मुहुः दर्शयत्याकृतिं गत्वा क्षयम् आप्यायते पुनः उपेक्षयास्य जायन्ते पीडका सप्तदारुणाः मांसलेष्ववकाशेषु मर्मस्वपि च सन्धिषु शराविका कच्चपिका जालिनी सर्षपी तथा अलजीविनताख्या च विद्रदी चेति सप्तमी अन्तोन्नता मध्यनिम्ना श्यावाक्लेदरुगन्विता शराविका स्यात्पीडका शरावाकृतिसंस्थिता अवगाढार्तिनिस्तोदा महावास्तुपरिग्रहा श्लक्षणा कच्छपपृष्ठा भापीडका कच्छपीमता स्तब्धा शिरा जालवती स्निग्धा श्रावा महाशया रुजा निस्तोदबहुला सूक्ष्मच्छिद्रा च जालिनी पीडका नातिमहती क्षिप्रपाका महारुजा शर्षपी शर्षपाभाभी पीडकाभिश्चिता भवेत् दहति त्वचमुत्थाने तृष्णामोहज्वरप्रदा विसर्पत्यनिशं दुःखात् दहत्यग्निरिवालजी अवगाढरुजा क्लेदा पृष्ठे वाप्युदरेऽपि वा महती विनता नीला पीडका विनता मता विद्रधिं द्विविधाम् आहुर्बाह्याम् आभ्यन्तरीं तथा बाह्या त्वक्स्नायुमांसोत्था कण्डराभा महारुजा
शीतकान्न विदायुष्ण रुक्षशुष्कातिभोजनात् विरुद्धार्जीर्णसङ्क्लिष्ट विषमासात्म्यभोजनात् व्यापन्न बहुमद्यत्वात् वेगसन्धारणाच्छ्रमात् जिह्मव्यायाम शयनात् अतिभाराद्वमैथुनात् अन्तः शरीरे मांसासृक् आविशन्ति यदा मलाः तदा सञ्जायते ग्रन्थिर्गम्भीरस्थः सुदारुणः हृदये क्लौम्नि यकृति प्लीनि कुक्षौ च वृक्कयोः नाभ्यां वंक्षणयोर्वापि वस्तौ वा तीव्रवेदनः दुष्टरक्तातिमात्रत्वात् स वै शीघ्रं विदह्यते ततः शीघ्रविदाहित्वात् विद्रधीत्यभिधीयते व्यधच्छेदभ्रमाणाः शब्दस्फुरणसर्पणै वाति किं पेत्ति किं तृष्णा दाहमोहमदज्वरैः जृम्भोत्क्लेशारुचिस्तम्भ शीतकैश्लेष्मि किं विदुः सर्वासु च महच्छूलं विद्रधीषूपजायते शस्त्रास्त्रैर्भिद्यत इव चोल्मुखैरिव दह्यते विद्रधीव्यम्लतायाता वृश्चिकैरिव दस्यते तनुरुक्षारुणं श्यावं फेनिलं वातविद्रधि तिलमाशकुलत्थोद सन्निभं पित्तविद्रधि श्लेष्मिकी स्रवति श्वेतं पिच्छिलं बहलं बहु लक्षणं सर्वमेवैतत् भजते सान्निपातिकी अथासां विद्रधीनां साध्यासाध्यत्वविशेषज्ञानार्थं स्थानकृतं लिङ्गविशेषम् उपदेक्ष्यामः तत्र प्रधानमर्मजायां विद्रद्यां रद्घट्टनतमकप्रमोहकासश्वासाः क्लोमजायां पिपासामुखशोषगलग्रहाः यकृज्जायां श्वासः प्लीहजायाम् उच्छ्वासोपरोधः कुक्षिजायां कुक्षिपार्श्वान्तरांशूलं वृक्कजायां पृष्ठकटिग्रहः नाभिजायां हिक्का वंक्षणजायां सक्थिसादः वस्तिजायां कृच्छ्र पूतिमूत्रवर्चसत्वं चेति पक्वप्रभिन्नासूर्ध्वजासु मुखात् श्रावः स्रवति अधोजासु गुदात् उभयतस्तु नाभिजासु आसाम्रन्नाभिबस्तिजाः परिपक्वाः सान्निपातिकी च मरणाय शेषाः पुनः कुशलम् आशुप्रतिकारिणं चिकित्सकम् आसाद्य उपशाम्यन्ति तस्मात् अचिरोत्थितां विद्रधिं शस्त्रसर्पविद्युत् अग्नितुल्यां स्नेहविरेचनैः आश्वेवोपक्रमेत् सर्वशो गुल्मवच्चेति भवन्ति चात्र विना प्रमेहमप्येता जायन्ते दुष्टमेधसः तावच्चैतान् लक्ष्यन्ते यावत् वास्तुपरिग्रहः शराविका कच्छपिका जालिनी चेति दुःसह जायन्ते ताह्यतिबला प्रभूत श्लेष्ममेधसः शर्षपी चालजी चैव विनता विद्रधी च या साध्यः पित्तोल्बणास्तास्तु सम्भवन्त्यल्पमेधसः मर्म स्वंसे गुदे पाण्यो स्तने सन्धिषु पादयोः जायन्ते यस्य पीडिका सप्रमेही न जीवति तथान्या पीडिका सन्ति रक्तपीतासितारुणा पाण्डुरा पाण्डुवर्णाश्च भस्माभामे च कप्रभाः मृद्व्यश्च कठिनाश्चान्यः
स्थूलाः सूक्ष्मास्तथा पराः मन्दवेगा महावेगा स्वल्पशूला महारुजः ता बुद्ध्वा मारुतादीनां यथाश्वैर्हेतुलक्षणे ब्रूयात् उपचरेच्चाशु प्राग् उपद्रवदर्शनात् त्रेट्श्वासमांससङ्कोऽथ मोहहि कामदज्वराः विसर्पमर्मसंरोधा पीडकानाम् उपद्रवाः क्षयः स्थानं च वृद्धिश्च दोषाणां त्रिविधा गतिः ऊर्ध्वं चाधश्च तिर्यक् च विज्ञेया त्रिविधा परा त्रिविधा चापरा कोष्ठ शाखा मर्मास्ति सन्धिषु इत्युक्ता विधिभेदेन दोषाणां त्रिविधा गतिः चयप्रकोपप्रशमा पित्तादीनां यथाक्रमं भवन्त्येकैकशः षट्सु कालेष्वभ्रागमादिषु गतिः कालकृता चैषा चयाद्या पुनरुच्यते गतिश्च द्विविधा दृष्टा प्राकृती वैकृती च या पित्तादेवोष्मणः पक्तिर्नराणाम् उपजायते तच्च पित्तं प्रकूपितं विकारान् कुरुते बहून् प्राकृतस्तु बलं श्लेष्मा विकृतो मल उच्यते स चैवोजः स्मृतः काये स च पाप्मोपदिश्यते सर्वा हि चेष्टा वा तेन स प्राणः प्राणिनां स्मृतः तेनैव रोगा जायन्ते तेन चैवोपरुध्यते नित्यं सन्निहितामित्रं समीक्ष्यात्मानमात्मवान् नित्यं युक्तः परिचरेत् इच्छन्नायुरनित्वरम् तत्र श्लोको शिरोरोगा सरद्रोगा रोगा मानविकल्पजा क्षयः स पीडकाश्चोक्ता दोषाणां गतिरेव च कियन्तः शिरसि यस्मिन् न ध्यायेत् तत्त्वदर्शिना ज्ञानार्थं विषजां चैव प्रजानां च हितैषिणा इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने कियन्तः शिरसि यो नाम सप्तदशोऽध्यायः इति श्री धन्वन्तरिरर्पणमस्तु।